श्रीऋणमोचननृसिंहस्तोत्रम् देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रूजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात् सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा श्रीहोलिकास्तोत्रम् पापं तापं च दहनं कुरु कल्याणकारिणी होलिके त्वं जगद्धात्री होलिकायै नमो नमः होलिके त्वं जगन्माता सर्वसिद्धिप्रदायिनी ज्वालामुखी दारुणा त्वं सुखशान्तिप्रदा भव वन्दितासि सुरेन्द्रेण ब्रह्मणा शङ्करेण च अतस्त्वं पाहि नो देवी भूते भूतिप्रदा भव अस्माभिर्भयसन्त्रस्तैः कृत्वा त्वं होलिबालिशैः अतस्त्वां पूजयिष्यामि भूते भूतिप्रदा भव त्वदग्नित्रिः परिक्रम्य गायन्तु च हसन्तु च जल्पन्तु स्वेच्छया लोकाः निःशङ्का यस्य यन्मतं देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रूजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इत्थं यः पठते नित्यं ऋणमोचनसिद्धये
अनृडो जायते शीघ्रं धनं विपुलमाप्नुयात् सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा पापं तापं च दहनं कुरु कल्याणकारिणी होलिके त्वं जगद्धात्री होलिकायै नमो नमः होलिके त्वं जगन्माता सर्वसिद्धिप्रदायिनी ज्वालामुखी दारुणा त्वं सुखशान्तिप्रदा भव वन्दितासि सुरेन्द्रेण ब्रह्मणा शङ्करेण च अतस्त्वं पाहि नो देवी भूते भूतिप्रदा भव अस्माभिर्भयसन्त्रस्तैः कृत्वा त्वं होलिबालिशैः अतस्त्वां पूजयिष्यामि भूते भूतिप्रदा भव त्वदग्नित्रिः परिक्रम्य गायन्तु च हसन्तु च जल्पन्तु स्वेच्छया लोकाः निःशङ्का यस्य यन्मतं देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रूजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृडो जायते शीघ्रं धनं विपुलमाप्नुयात् सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा पापं तापं च दहनं कुरु कल्याणकारिणी होलिके त्वं जगद्धात्री होलिकायै नमो नमः होलिके त्वं जगन्माता सर्वसिद्धिप्रदायिनी ज्वालामुखी दारुणा त्वं सुखशान्तिप्रदा भव वन्दितासि सुरेन्द्रेण ब्रह्मणा शङ्करेण च अतस्त्वं पाहि नो देवी भूते भूतिप्रदा भव अस्माभिर्भयसन्त्रस्तैः कृत्वा त्वं होलिबालिशैः अतस्त्वां पूजयिष्यामि भूते भूतिप्रदा भव त्वदग्नित्रिः परिक्रम्य गायन्तु च हसन्तु च जल्पन्तु स्वेच्छया लोकाः निःशङ्का यस्य यन्मतं देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये
आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रूजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृढो जायते शीघ्रं धनं विपुलमाप्नुयात् सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा पापं तापं च दहनं कुरु कल्याणकारिणी होलिके त्वं जगद्धात्री होलिकायै नमो नमः होलिके त्वं जगन्माता सर्वसिद्धिप्रदायिनी ज्वालामुखी दारुणा त्वं सुखशान्तिप्रदा भव वन्दितासि सुरेन्द्रेण ब्रह्मणा शङ्करेण च अतस्त्वं पाहि नो देवी भूते भूतिप्रदा भव अस्माभिर्भयसन्त्रस्तैः कृत्वा त्वं होलिबालिशैः अतस्त्वां पूजयिष्यामि भूते भूतिप्रदा भव त्वदग्नित्रिः परिक्रम्य गायन्तु च हसन्तु च जल्पन्तु स्वेच्छया लोकाः निःशङ्का यस्य यन्मतं देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रूजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृढो जायते शीघ्रं धनं विपुलमाप्नुयात् सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा पापं तापं च दहनं कुरु कल्याणकारिणी होलिके त्वं जगद्धात्री होलिकायै नमो नमः
होलिके त्वं जगन्माता सर्वसिद्धिप्रदायिनी ज्वालामुखी दारुणा त्वं सुखशान्तिप्रदा भव वन्दितासि सुरेन्द्रेण ब्रह्मणा शङ्करेण च अतस्त्वं पाहि नो देवी भूते भूतिप्रदा भव अस्माभिर्भयसन्त्रस्तैः कृत्वा त्वं होलिबालिशैः अतस्त्वां पूजयिष्यामि भूते भूतिप्रदा भव त्वदग्नित्रिः परिक्रम्य गायन्तु च हसन्तु च जल्पन्तु स्वेच्छया लोकाः निःशङ्का यस्य यन्मतम् देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रूजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानां भक्तानां भयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात् सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा पापं तापं च दहनं कुरु कल्याणकारिणी होलिके त्वं जगद्धात्री होलिकायै नमो नमः होलिके त्वं जगन्माता सर्वसिद्धिप्रदायिनी ज्वालामुखी दारुणा त्वं सुखशान्तिप्रदा भव वन्दितासि सुरेन्द्रेण ब्रह्मणा शङ्करेण च अतस्त्वं पाहि नो देवी भूते भूतिप्रदा भव अस्माभिर्भयसन्त्रस्तैः कृत्वा त्वं होलिबालिशैः अतस्त्वां पूजयिष्यामि भूते भूतिप्रदा भव त्वदग्नित्रिः परिक्रम्य गायन्तु च हसन्तु च जल्पन्तु स्वेच्छया लोकाः निःशङ्का यस्य यन्मतम् देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रूजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्विदिग्भयनाशनं
श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानां भक्तानां भयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृढो जायते शीघ्रं धनं विपुलमाप्नुयात् सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा पापं तापं च दहनं कुरु कल्याणकारिणी होलिके त्वं जगद्धात्री होलिकायै नमो नमः होलिके त्वं जगन्माता सर्वसिद्धिप्रदायिनी ज्वालामुखी दारुणा त्वं सुखशान्तिप्रदा भव वन्दितासि सुरेन्द्रेण ब्रह्मणा शङ्करेण च अतस्त्वं पाहि नो देवी भूते भूतिप्रदा भव अस्माभिर्भयसन्त्रस्तैः कृत्वा त्वं होलिबालिशैः अतस्त्वां पूजयिष्यामि भूते भूतिप्रदा भव त्वदग्नित्रिः परिक्रम्य गायन्तु च हसन्तु च जल्पन्तु स्वेच्छया लोकाः निःशङ्का यस्य यन्मतं देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रूजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानां भक्तानां भयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृढो जायते शीघ्रं धनं विपुलमाप्नुयात् सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा पापं तापं च दहनं कुरु कल्याणकारिणी होलिके त्वं जगद्धात्री होलिकायै नमो नमः होलिके त्वं जगन्माता सर्वसिद्धिप्रदायिनी ज्वालामुखी दारुणा त्वं सुखशान्तिप्रदा भव वन्दितासि सुरेन्द्रेण ब्रह्मणा शङ्करेण च अतस्त्वं पाहि नो देवी भूते भूतिप्रदा भव अस्माभिर्भयसन्त्रस्तैः
कृत्वा त्वं होलिबालिशैः अतस्त्वां पूजयिष्यामि भूते भूतिप्रदा भव त्वदग्नित्रिः परिक्रम्य गायन्तु च हसन्तु च जल्पन्तु स्वेच्छया लोकाः निःशङ्का यस्य यन्मतं देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रूजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानां भक्तानां भयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृढो जायते शीघ्रं धनं विपुलमाप्नुयात् सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा पापं तापं च दहनं कुरु कल्याणकारिणी होलिके त्वं जगद्धात्री होलिकायै नमो नमः होलिके त्वं जगन्माता सर्वसिद्धिप्रदायिनी ज्वालामुखी दारुणा त्वं सुखशान्तिप्रदा भव वन्दितासि सुरेन्द्रेण ब्रह्मणा शङ्करेण च अतस्त्वं पाहि नो देवी भूते भूतिप्रदा भव अस्माभिर्भयसन्त्रस्तैः कृत्वा त्वं होलिबालिशैः अतस्त्वां पूजयिष्यामि भूते भूतिप्रदा भव त्वदग्नित्रिः परिक्रम्य गायन्तु च हसन्तु च जल्पन्तु स्वेच्छया लोकाः निःशङ्का यस्य यन्मतं देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रूजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहैः पीडितानां भक्तानां भयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये
वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात्। सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा। पापं तापं च दहनं कुरु कल्याणकारिणी। होलिके त्वं जगद्धात्री होलिकायै नमो नमः। होलिके त्वं जगन्माता सर्वसिद्धिप्रदायिनी। ज्वालामुखी दारुणा त्वं सुखशान्तिप्रदा भव। वन्दितासि सुरेन्द्रेण ब्रह्मणा शङ्करेण च। अतस्त्वं पाहि नो देवी भूते भूतिप्रदा भव। अस्माभिर्भयसन्त्रस्तैः कृत्वा त्वं होलिबालिशैः। अतस्त्वां पूजयिष्यामि भूते भूतिप्रदा भव। त्वदग्नित्रिः परिक्रम्य गायन्तु च हसन्तु च जल्पन्तु स्वेच्छया लोकाः निःशङ्का यस्य यन्मतम्। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रूजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहैः पीडितानां भक्तानां भयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। इत्थं यः पठते नित्यं ऋणमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात्। सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा। पापं तापं च दहनं कुरु कल्याणकारिणी। होलिके त्वं जगद्धात्री होलिकायै नमो नमः। होलिके त्वं जगन्माता सर्वसिद्धिप्रदायिनी। ज्वालामुखी दारुणा त्वं सुखशान्तिप्रदा भव। वन्दितासि सुरेन्द्रेण ब्रह्मणा शङ्करेण च। अतस्त्वं पाहि नो देवी भूते भूतिप्रदा भव। अस्माभिर्भयसन्त्रस्तैः कृत्वा त्वं होलिबालिशैः। अतस्त्वां पूजयिष्यामि भूते भूतिप्रदा भव। त्वदग्नित्रिः परिक्रम्य गायन्तु च हसन्तु च जल्पन्तु स्वेच्छया लोकाः निःशङ्का यस्य यन्मतम्। इति श्रीहोलिकास्तोत्रं सम्पूर्णम्।